रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये उमापतये पशुपतये नमो नमः सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रस्सन्महो नमो नमः विश्वं भोगं भुवनं चित्रं बहुधा जातं जायमानं जयत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु रुद्रस्तस्मै रुद्राय नमोऽस्तु नमस्कार रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नयोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च पूर्व्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः दार्याय च लाज्याय च नमः शश्याय च भेद्याय च नमः शिरस्याय च प्रवाक्याय च षष्ठमे अपगष्टमे प्रियञ्चमे कामष्टमे कामष्टमे सौमनष्टमे मञ्चमे श्रेयष्टमे वस्यष्टमे षष्ठमे भगष्टमे द्रविणञ्चमे यन्ताचमे धर्ताचमे क्षेमष्टमे श्रुतिष्टमे विष्पञ्चमे गुहष्टमे संविञ्चमे ज्ञाष्टमे सूष्टमे प्रसूनीर् बृहस्पतिर्धामधानिषदं सषद्विश्वे देवासु प्रवाच पृथिवीमातर्भावायुं शान्तिः तपुष्टुभिगस्पृशः सुधन्वायो विश्वस्य क्षयातिहे जगस्य यक्ष्वामहे सोमनसाया रुद्रं नमो गृद्धेवमसोरङ्गवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवन्दनः एते सहस्रमयुतं वाचामुद्यावत्याय हन्तवे आदियज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ भीमाय देवाय नमः ॐ महते देवाय नमः ॐ भवस्य देवस्य पत्न्यै नमः ॐ शर्वस्य देवस्य पत्न्यै नमः ॐ ईशानस्य देवस्य पत्न्यै नमः ॐ शुभते देवस्य पत्न्यै नमः ॐ रुद्रस्य देवस्य पत्न्यै नमः ॐ रुद्रस्य देवस्य पत्न्यै नमः ॐ भीमस्य देवस्य पत्न्यै नमः ॐ महतो देवस्य पत्न्यै नमः ॐ निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थानिपाणिमन्त्रं पवित्रं सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनादि भवे भवस्वमात् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः फलविकरणाय नमो फलविकरणाय नमो फलाय नमो फलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सहस्रधारेण पावमान्यः पुनन्तु राजापत्यं पवित्रं सोऽद्यामगुं हिरण्यं तेन ब्रह्मविदो वयं भूतं ब्रह्मगुणीमहे
पुरस्समेते सहमा पुनातो स्वामस्वस्यावरणस्समेत्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु उत्तिष्ठति व्रतमुपयन्तमनोपयन्ति तैरेव सहावभृतमवैति सतिष्ठमे चतुर्विंशतिष्ठमे पाविंशतिष्ठमे द्वात्रिविंशतिष्ठमे षड्विंशतिष्ठमे चतुश्चत्वारिंशतिष्ठमे अष्टाचत्वारिंशतिष्ठमे वाजश्च प्रसवश्च कृतश्च सुवश्च मूर्धा च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च पार्वतीपदये हर हर What are you going for?